चाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला गांधारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्णगोलमकरा दुर्योधनावर्तिनी सोतेन खलु पाण्डवैरणनदी कैवर्तक केशवः पाराशरीयवचस्सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरम् हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। By seeking blessings from the Vikram Vinashaka, and we render to you this song by Shankar Mahadevan, which is in the Aditala. गणदेवस्ताय गणाधि
prayer to the Mother Goddess. We pray to her for the rains to recede in Chennai and for the safety of the victim of nature's fury. And the Thala is an Ekathala. Guru Adi Shankaracharya is a stotram to praise the fierce Mahishasura Mardini, and it is in the Raga Revati, and the Thala is Ekathala.